ॐ गुं गुरुभ्यो नमः। ॐ सं सरस्वती। ॐ ॐ गजाननाय नमः। ॐ गजाननाय नमः। ॐ गणाध्यक्षाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विघ्नराजाय नमः। विघ्नराजाय नमः। ॐ विनायकाय ॐ नमः। विनायकाय नमः। ॐ द्वयमाधुराय ॐ नमः। देवाय नमः। ॐ द्विमुखाय नमः। ॐ द्विमुखाय नमः। ॐ प्रमुखाय नमः। ॐ प्रमुखाय नमः। ॐ सुमुखाय नमः। ॐ सुमुखाय नमः। ॐ हृदिने नमः। ॐ हृदिने नमः। ॐ सुप्रदीपाय नमः। ॐ सुप्रदीपाय नमः। ॐ सुरनिधये नमः। ॐ सुरनिधये नमः। ॐ सुराध्यक्षाय ॐ नमः। सुराध्यक्षाय नमः। ॐ सुरारिज्ञाय नमः। ॐ सुरारिज्ञाय नमः। ॐ महागणपतये ॐ महागणपतये नमः। ॐ मान्याय नमः। ॐ मान्याय नमः। ॐ महाकालाय नमः। ॐ महाकालाय नमः। ॐ महाबलाय नमः। ॐ महाबलाय नमः। ॐ हेरम्भाय नमः। ॐ हेरम्भाय नमः। ॐ लम्बजडराय नमः। ॐ लम्बजडराय नमः। ॐ ह्रस्वग्रीवाय ॐ नमः। ह्रस्वग्रीवाय नमः। ॐ महोदराय ॐ नमः। महोदराय नमः। ॐ मदोत्कटाय ॐ नमः। मदोत्कटाय नमः। ॐ महावीराय ॐ नमः। महावीराय नमः। ॐ मन्त्रिणे नमः। ॐ मन्त्रिणे नमः। ॐ मङ्गलस्वराय नमः। ॐ मङ्गलस्वराय नमः। ॐ प्रमथाय नमः। ॐ प्रमथाय नमः। ॐ प्रथमाय नमः। ॐ प्रथमाय नमः। ॐ राजाय नमः। ॐ राजाय नमः। ॐ विघ्नकर्त्रे नमः। ॐ विघ्नकर्त्रे नमः। ॐ विघ्नहन्त्रे नमः। ॐ विघ्नहन्त्रे नमः। ॐ विश्वनेत्रे नमः। ॐ विश्वनेत्रे नमः। ॐ विराट्पदये नमः। ॐ विराट्पदये नमः। ॐ श्रीपदये नमः। ॐ श्रीपदये नमः। ॐ वाग्पदये नमः। ॐ वाग्पदये नमः। ॐ शृङ्गारिणे नमः। ॐ शृङ्गारिणे नमः। ॐ आश्रितवत्सलाय नमः। ॐ आश्रितवत्सलाय नमः। ॐ शिवप्रियाय नमः। ॐ शिवप्रियाय नमः। ॐ शीघ्रकारिणे ॐ नमः। शीघ्रकारिणे नमः। ॐ शाश्वताय नमः। ॐ शाश्वताय नमः। ॐ बलाय नमः। ॐ बलाय नमः। ॐ विरोधिताय नमः। ॐ विरोधिताय नमः। ॐ भवात्मजाय नमः। ॐ भवात्मजाय नमः। ॐ पुराणपुरुषाय नमः। ॐ पुराणपुरुषाय नमः। ॐ भूषणे नमः। ॐ भूषणे नमः। ॐ पुष्करोक्षिप्तवारिणे नमः। ॐ पुष्करोक्षिप्तवारिणे नमः। ॐ अग्रगण्याय ॐ अग्रगण्याय नमः। ॐ अग्रपूज्याय ॐ अग्रपूज्याय नमः। ॐ अग्रगामिने नमः। ॐ अग्रगामिने नमः। ॐ मन्त्रकृते नमः। ॐ मन्त्रकृते नमः। ॐ जामीकरप्रभाय नमः। ॐ जामीकरप्रभाय ॐ नमः। सर्वाय नमः। ॐ सर्वाय नमः। ॐ सर्वोपास्याय नमः। ॐ सर्वोपास्याय ॐ नमः। सर्वकर्त्रे नमः। ॐ सर्वकर्त्रे नमः। ॐ सर्वनेत्रे नमः। ॐ सर्वनेत्रे नमः। ॐ सर्वसिद्धिप्रदाय नमः। ॐ सर्वसिद्धिप्रदाय ॐ नमः। सर्वसिद्धये ॐ नमः। सर्वसिद्धये नमः। ॐ पञ्चहस्ताय नमः। ॐ पञ्चहस्ताय नमः। ॐ पार्वतीं नन्दनाय नमः। ॐ पार्वतीनन्दनाय नमः। ॐ प्रभवे नमः। ॐ प्रभवे नमः। ॐ कुमारगुरवे नमः। ॐ कुमारगुरवे नमः। ॐ अक्षोभ्याय नमः। ॐ अक्षोभ्याय नमः। ॐ कुञ्जरासुरभञ्जनाय नमः। ॐ कुञ्जरासुरभञ्जनाय नमः। ॐ प्रमोदाय नमः। ॐ प्रमोदाय नमः। ॐ मोदकप्रियाय नमः। ॐ मोदकप्रियाय नमः। ॐ कान्तिमते नमः। ॐ कान्तिमते नमः। ॐ धृतिमते नमः। ॐ धृतिमते नमः। ॐ कामिने नमः। ॐ कामिने नमः। ॐ कवित्तवनप्रियाय ॐ नमः। कवित्तवनप्रियाय नमः। ॐ ब्रह्मचारिणे नमः। ॐ ब्रह्मचारिणे नमः। ॐ ब्रह्मरूपिणे ॐ नमः। ब्रह्मरूपिणे नमः। ॐ ब्रह्मविद्यादिभानुभवे नमः। ॐ ब्रह्मविद्यादिभानुभवे नमः। ॐ विष्णवे नमः। ॐ विष्णवे नमः। ॐ विष्णुप्रियाय नमः। ॐ विष्णुप्रियाय ॐ नमः। भक्तजीविताय ॐ नमः। भक्तजीविताय नमः। ॐ जितमन्मथाय ॐ नमः। जितमन्मथाय नमः। ॐ ऐश्वर्यकारणाय ॐ नमः। ऐश्वर्यकारणाय ॐ नमः। ध्यायसे नमः। ॐ ध्यायसे नमः। ॐ यक्षकिन्नरसेविताय नमः। ॐ यक्षकिन्नरसेविताय नमः। ॐ गङ्गासुताय नमः। ॐ गङ्गासुताय नमः। ॐ गणाधीशाय ॐ नमः। गणाधीशाय नमः। ॐ गम्भीरनिरताय नमः। ॐ गम्भीरनिरताय नमः। ॐ वडवे नमः। ॐ वडवे नमः। ॐ अभीष्टवरदायिने ॐ नमः। अभीष्टवरदायिने नमः। ॐ ज्योतिषे नमः। ॐ ज्योतिषे नमः। ॐ भक्तनिधये नमः। ॐ भक्तनिधये नमः। ॐ भावगम्याय नमः। ॐ भावगम्याय नमः। ॐ मङ्गलप्रदाय नमः। ॐ मङ्गलप्रदाय नमः। ॐ अव्यक्ताय नमः। ॐ अव्यक्ताय नमः। ॐ अप्राकृतपराक्रमाय नमः। अप्राकृतपराक्रमाय ॐ सत्यधर्मिणे नमः। ॐ सत्यधर्मिणे नमः। ॐ सखये नमः। ॐ सखये नमः। ॐ सरसाम्बुनिधये ॐ सरसाम्बुनिधये ॐ नमः। महेशाय नमः। नमः। ॐ महेशाय नमः। ॐ दिव्याङ्गाय नमः। दिव्याङ्गाय नमः। ॐ मणिकिङ्किणिमेखलाय ॐ मणिकिङ्किणिमेखलाय ॐ समस्तदेवतामूर्तये नमः। ॐ समस्तदेवतामूर्तये नमः। ॐ सहिष्णवे नमः। ॐ सहिष्णवे ॐ नमः। सततोद्धिताय नमः। ॐ सततोद्धिताय नमः। ॐ विघातकारिणे नमः। ॐ विघातकारिणे नमः। ॐ विश्वदृशे नमः। ॐ विश्वदृशे नमः। ॐ विश्वरक्षाकृते नमः। ॐ विश्वरक्षाकृते नमः। ॐ कल्याणगुरवे नमः। ॐ कल्याणगुरवे नमः। ॐ उन्मत्तवेषाय ॐ नमः। उन्मत्तवेषाय नमः। ॐ अपराजिते ॐ अपराजिते नमः। ॐ समस्तजगदाधाराय ॐ समस्तजगदाधाराय ॐ सत् ऐश्वर्यं ॐ सत्यैश्वर्यप्रदाय नमः। ॐ आक्रान्तचिदचिद्भ्रभवे नमः। ॐ आक्रान्तचिदचिद्भ्रभवे नमः। ॐ श्री विघ्नेश्वराय ॐ श्री विघ्नेश्वराय नमः। ॐ गणपतये नमः। गणपतये नमः। ॐ बालगणपतये नमः। ॐ महागणपतये नमः। ॐ पञ्चवक्त्राय नमः। ॐ सर्वसङ्कटहर गणपतये नमः। ॐ विघ्नेश्वराय नमः।